ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण तृतीय स्कंध द्वाविंशोऽध्यायः। देवहूतिंक सहित कर्दम प्रजापतिंक विवाह। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः। मैत्रेय उवाच एवम् आविष्कृताशेष गुणकर्मोदयो मुनिं सव्रीड इव तं सम्राडु पारतम् उवाच। मनोरुवाच ब्रह्मा सृजत्स्वमुखतो जुष्मानात्मपरिविष्टया छन्दो मस्तपो विद्या योगयुक्तानलम्पडान् तत्राणाया सृजत्स्मास्मन् दोःस्रहसात्सहस्रपात् हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्ष्यते। अतो ह्यन्योन्यमात्मानं ब्रह्म क्षत्रं च रक्षति स्मावयौ देवः सजः सदात्मकः। तव सन्दर्शनादेव छिन्ना मे सर्वसंशया यत्स्वयं भगवान् प्रीत्या धर्ममाह निरीक्षणो। दृष्ट्या मे भगवान् दृष्टो दुर्दर्शो कृतात्मनां दृष्ट्या पादरजः पृष्ठं छिन्ना मे भवतः शिवम्। दृष्ट्या त्वया न शिष्टोऽहं कृतश्चानुग्रहो महान् अपावृतैः कर्णरन्ध्रैर्जुष्टादिष्टो सतिर्गिरः। स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम श्रोतुर्मर्हसि दीनस्य श्रावितं कृपया मुने। प्रियव्रतोत्तानपदो स्वसेयं दुहिता मम अन्विच्छति पतिं युक्तं वयःशीलगुणादिभिः। यदा तु भवतः शीलश्रुतरूपवयोगुणान् अशृणोन्नारदादेशः
त्वयाश्रित कृतनिश्चया तत्प्रतीक्ष्य द्विजाग्रे मां श्रद्धयोपहृतां मया सर्वात्मनानुरूपां ते गृहमेधीषु कर्मसु उद्यतस्य हि कामस्य प्रतिबाधो न शस्यते अपि निर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः ज उद्यतमनादृत्य कीनाशमभिजातते खीयते जत्रसः शीतं मानश्चावज्ञया हता अहं त्रात्वा शृणवं विद्वन् विवाहार्थं समुद्यतम् अतस्त्वम् उपकुर्बाण प्रत्तां प्रतिगृहाण मे ऋषिरुवाच बाढामुद्बोढुकामो अप्रमत्ता च दातुमाज आवयोरनुरूपोऽस्य बाध्यो वैवाहिको विधि कामः स भूयन् नरदेवतेस्य पुत्रः समाम्नाय अभिधयु प्रतीतः क एव ते तन्नया नाद्रियेत स्वयैव कान्त्या क्षिपतिमिव श्रियम् जाह्नर्म्यपृष्ठे कृणदङ्घ्रिशोभां विक्रीडतिं कन्दुकविवलाख्यं विश्वावशून्यपतत्स्वाद्विमानात् विलोक्य सम्मोहो विमूढचेता तां प्रार्थयन्तीं ललनाललामम् असेवितश्रीचरणैर्दृष्टां वत्सां मनोरुच्चपदः स्वसारं को नानुमन्येत बुधोऽभिजाताम् अतो भजिष्ये समयेन साध्वीं यावत्यजो बिभृततात्मनो मे अतो धर्मान् पारमहंस्यामुख्यान् शुक्लप्रोक्तान् बहु मन्ये विहिंसान् जतो भवत् विश्वमिदं विचित्रं संस्थास्यते यत्र च वावतिष्ठते प्रजापतीनां प्रतिरेशमह्यं परं प्रमाणं भगवानन्तः मैत्रेय उवाच स उग्रधन्वन् यतो देवावभासे आसिच्च तृष्णीमरविन्दनाभं धियोपगृह्णन् स्मितशोभितेन मुखेन चेत लुलुभे देवहूत्याः सोऽनुज्ञात्वा व्यवसितं महिष्या दुहितुस्फुटं तस्मै गुणगणाढ्याय ददौ तुल्यां प्रहर्षितः शतरूपा महाराज्ञी पारिब्रह्मणाधनान् दम्पत्यो पर्जदात् प्रीत्या भूषावासः परिच्छदान् प्रत्तां दुहितरं सम्राट् सदृख्याय गतव्यथः उपगुह्य च बाहुभ्यात् कण्ठेन सिताशयः असत्क्लोमवस्तद्विरहं मुञ्चन् बाष्पकलां आसिञ्चदम्बवत्सेऽसि नेत्रोर्जैर्दुहितुः शिखाः आमन्त्र्य तं मुनिवरम् अनुज्ञातः सहानुग प्रतस्थे रथमारुह्य सवार्ज्य स्वपुरं नृपः उभयोर्ऋषिकुल्यायाः सरस्वत्या सुरोधस ऋषीणाम् उपसन्तानं पश्यानहमाश्रमसम्पदः तमयान्तम् अभिप्रेत्य ब्रह्मा वर्तात् प्रजापतिं गीतसंस्तुतिवादित्रैः प्रतीयुः प्रहर्षितः बर्हिस्मती नाम पुरी सर्वसम्पत्समन्विता न्यपतन् यत्र रोमाणि यज्ञसंज्ञं विधुन्वतः कुशाः काशाश्च एवासं शश्वद्धर् वर्चसः ऋषयोजैः पराभाव्य यज्ञघ्नान् यज्ञमीरे कुशकाशमयं बर्हि अस्तिज्य भगवान् मनु अजजत् यज्ञपुरुषं लब्धा स्थानं जतो भुवम् बर्हि स्मतिं नाम विभुर्जां निर्विर्ष समावसत् तस्यां प्रविष्टभवनं तापत्रयविनाशनम् सभार्य सप्रजः कामान् बुभुजेन्याविरोधत संगीयमानसत्कीर्ति शस्त्रिभिः सुरगायकैः प्रत्युषेष्वन्नुबद्धेन सुधा शृण्वन् हरे कथा
निष्पातं योगमायासु मुनिं स्वायम्भुवं मनुं यदा भ्रंशयितुं भोगा न सैकुर्भगवत्परम् अजातो जामस्तस्यासन् जाम स्वानन्तरजापनः शृण्वतो ध्यायतो विष्णुः कुर्वतो बुव्रतः कथा स एवं स्वान्तरं निन्ये युगानामेकसप्ततिं वासुदेव प्रसङ्गेन परिभूत गतित्रयः शारीरा मानसा दिव्या वयासेते यतमानुषाः भौतिकाश्च कथं क्लेशा बाधन्ते हरिसंश्रयम् यः पृष्टो मुनिभिः प्राह धर्माणां विधानविधांशुवान् नॄणां वर्णाश्रमाणां च सर्वभूतहितः सदा एतत् आदिराजस्य मनोश्चरितमद्भुतं वर्णितं वर्णनीयस्य तदपत्योदयं शृणु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 22ोऽध्यायः भीमस्यापि ऋणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।